ईशादष्टोत्तरशधेतान्तपठलाश्रयं मुक्तिकोपनिषत्वेद्यं रामचन्द्रपदं भजेत् ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्छदे पूर्णस्य पूर्णमादाय पूर्णमेवा अवशिष्यदे ॐ शान्ति शान्ति शान्तिः हरिः ओं श्रीगुरुभ्यो नमः हरिः ओं अध शुक्लयजुर्वेदीयब्राह्मणभाग अन्तर्गतमुक्तिकोपनिषद्वितीयोऽध्यायं मन्त्रम् अन्बति ओन् मुदल् पारायणम् अपाने स्तङ्गदीप्राणः यावन्युदिहृदि तावा सा कुम्भकावस्था योगिहृयानुभूयते बहिस्तङ्गदी प्राणे यावन्नपान उद्गदः तावत् पूर्णां बहिष्टं कुम्भकं विदुः ब्रह्माकारमनोवृत्ति प्रवाहोऽहं कृतिं विना सम्प्रज्ञादसमाधिः स्याद् ध्यानाभ्यासप्रकर्षदः प्रशान्तवृत्तिकं चित्तं परमानन्ददायकं असम्प्रज्ञाद नायं समाधिर्योगिनां प्रियः प्रभाशून्यं मनश्शून्यं बुद्धिशून्यं चिदात्मकम् अदद् व्यावृत्तिरूपोऽसौ समाधिर्मुनिभावितः ऊर्ध्वपूर्णमधः पूर्णं मध्यपूर्णं शिवात्मकं साक्षात् विधिमुखो एष समाधिर्पारमार्तिकः दृढभावनया त्यक्त्वा पूर्वापरविचारणं यथाधानं पदार्थस्य भावना सा प्रकीर्तिदः भाविदं तीव्रसंवेगात् आत्मानायत्तदेव सः भवत्याशु कविश्रेष्ठ विगतेतरवासनः तादृग्रूपो हि पुरुषः वासना इव शीकृतः एतैव तद् सद्वस्तु इति विमुह्यति वासना वेगवैजित्र्या स्वरूपं न जहाति तद् भ्रान्तं पश्यति दुर्दृष्टिः सर्वं वासना वासनाद्विविधा प्रोक्ता शुद्धा च मलिना तथा मलिना जन्महेदुः स्याद् शुद्धा जन्मविनाशिनी अज्ञानसुघनाकारा घनाहङ्कारशालिनी पुनर्जन्मकरी प्रोक्ता मलिना वासना बुधैः पुनर्जन्माङ्गुरं त्यक्त्वा स्थितिसम्भ्रष्टबीजवद् बहुशास्त्रकथाकन्धां रोमन्देन वृथैव किम् अन्वेष्टव्यं प्रयत्नेन मारुते ज्योतिरान्दरं दर्शनादर्शनेन हित्वा स्वयं केवलरूपतः य आस्ते कविशार्मूले ब्रह्म स ब्रह्मा अधीत्यचतुरोवेदान् सर्वशास्त्राण्यन् अनेकशः ब्रह्मतत्त्वं न जानाति दर्वीपाकरसंन्यधा स्वदेहाशुजिगन्धेन न विरज्येदयः पुमान् विरागकारणं तस्य किमन्यौपदिश्यते अत्यन्तमलिनो देहः देही चात्यन्तनिर्मलः उभयोरन्दरं ज्ञात्वा कस्य शौचं विधीयते बद्धो हि वासना बद्धः मोक्षस्याद्वासनाक्षयः वासनानां संपरित्याज्य। मोक्षार्थीत्वम् अपत्यज्य मानासीर्वासना पूर्वं त्यक्त्वा विषयवासनाः मैत्र्याधिवासनामिर्गृहाणामलवासना ता अप्यदपरित्यज्य ताभिर्व्यवहरन्नपि अन्धशान्दनमस्नेहिन्मात्रवानः परित्यज्य मनोबुद्धिसमन्निदा शेषस्थिरसमाधानः मयित्वं भवत्मलक्षणा वर्णना स्पर्शमरूपमव्ययं तधारसं नित्यमकन्दवच्च यद् अनामगोत्रं मम रूपैदृशं भजस्व नित्यं पवनात्ममार्तिभन् दृशिस्वरूपं गगनोपमं परं सकृत् विभादम् अजमेकमक्षरम् अलेपकं सर्वगदं यदध्वयं तदेव चाहं सकलं विमुक्तौ दृशिस्तु शुद्धोऽहमविक्रियात्मकः नमीस्ति कश्चिद्विषयस्वभावतः पुरस्तिरऊर्ध्वादच्च सर्वतः सुपूर्णभूमा इतीह अजो अजोमरच्चैव तथा जरो मृदः स्वयं प्रभ सर्वगदोऽहमव्ययः न कारणं कार्यमतीत्य निर्मलः सदैव तृप्तोऽहमितिह भावया जीवन्मुक्तपदं त्यक्त्वा स्वदेहे कालसत्कृदे पवनो देहमुक्तत्वं इवां। तदेजा अभ्युक्तम् तद्विष्णो परमं पदं सधा पश्यन्दिसूरयः दिवीव चक्षुराततं तद्विप्रासो विपन्यवो जागृवागुंसस्ममिन्ददे विष्णोरत्यत्परमं पदं विष्णोरत्यत्परमं पदं विष्णोरत्यत्परमं पदम् ಸತ್ಯಂ ಸತ್ಯಂ ಸತ್ಯ ಸತ್ಯಪನಿ ಶುಕ್ಲಯುರ್ವೇದೀಯ ಬ್ರಾಹ್ಮಣ ಅಂತರ್ಗತ ಮುಕ್ತಿಪನಷ್ ಸಪ್ತ ಶುಕ್ಲಯಜುರ್ವೇದೀಯ ಬ್ರಾಹ್ಮಣ ಅಂತರ್ಗತ ಮುಕ್ತಿಕೋಪನ ಓ नमः परम षिभ्यो नमः परमर्षिभ्यो नमः परम ऋषिभ्यः ॐ तत्सद यदि ब्रह्मार्पणमस्तु मनोजवं मारुदतुल्यवेगं जितेन्द्रियं बुद्धिमदां वरिष्ठं वादाल्मजं वानरयुधमुख्यं श्रीरामदूदं शिरसा नमामि रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाय सीतायां पतये नमः यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुदीं नमत रक्षसान्दकम् यदक्षरं पदं भ्रष्टं मात्राहीनं जयत्पवे तत्सर्वं शम्यतां देवं नारायणं परमेश्वरं प्रसीदपरमेश्वरम् ईशादष्टोत्तरशदवेदान्तपठलाशयं मुक्तिकोपनिषद्वेद्यं रामचन्द्रपदं भजेत् ॐ पूर्णमदः पूर्णमिदं पूर्णाद् पूर्णमुदच्छदे पूर्णस्य पूर्णमादाय पूर्णमेवा अवशिष्यदे ॐ शान्ति शान्ति शान्तिः हरिः ओं श्रीगुरुभ्यो नमः हरिः ॐ तत्सद्